आदिदेवोऽसि देवानाम् ऐश्वर्यायत्वमीश्वरः आदिकर्तासि भूतानां देवदेवो दिवाकरः जीवनः सर्वभूतानां देवगन्धर्वरक्षसाम् मुनिकिन्नरसिद्धानां तदैवो रगपक्षिणा त्वब्रह्मत्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च वरुणस्तथा त्वं कालसृष्टिकर्ता च हर्त भर्ता धा प्रभुः सरितःसागरशीला विद्युदिन्द्रधनुषि च प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना ईश्वरात् परतो विद्या विद्याय परतः शिव शिवतर्पतो देवत्वमेव परमेश्वर सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुख सहस्रां सुसहस्रस्य सहस्रचरणेक्षण भूतादिर्भूर्भुवस्वश्च महसज्यं तपोजनः प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकं दुर्निरीक्षं सुरेन्द्राणाम् यद्रूपं तस्य ते नमः सुरसिद्धगणैर्धुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितम् सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुचिन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं वेदा परं लोकात् परं दिवः परमात्मेत्यभिज्ञातं यद्रूपं तस्य ते नमः अविज्ञेयमनालक्ष्य मद्यानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजरार्धनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वदनप्रदाय नमो नमः सर्वमतिप्रदाय आदिदेवोऽसि देवानाम् ऐश्वर्याय त्वमीश्वरः आदिकर्तासि भूतानाम् देवदेवो दिवाकरः जीवनः सर्वभूतानां देवगन्धर्वरक्षसां मुनि किन्नरसिद्धानां तदैवो रगपक्षिणाम् त्वब्रह्मत्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विभस्वान्वरुणस्तधा त्वं कालसृष्टिकर्ता च हर्त भर्ता धा प्रभुः सरितः विद्युदिन्द्रधनुषि च प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना ईश्वरात् परतो विद्या विद्याय परतः शिव शिवतर्पतो देवत्वमेव परमेश्वर सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुख सहस्रांशुसहस्रस्य सहस्रचरणेक्षणा भूतादिभूर्भुवस्वश्च महसच्यं तपोजनः प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकम् दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्भुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितं सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुच्यन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञा परं वेदात् परं लोकात् परं दिवः परमात्मेत्यभिज्ञातं यद्रूपं तस्य ते नमः अविज्ञेयमनालक्ष्य मध्यानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजराधनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वदनप्रदाय नमो नमः सर्वमतिप्रदाय आदिदेवोऽसि देवानां ऐश्वर्याय त्वमीश्वरः आदिकर्तासि भूतानां देवदेवो दिवाकरः जीवनः सर्वभूतानां देवगन्धर्वरक्षसा तदैवो स्वब्रह्मत्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान् त्वं कालसृष्टिकर्ता च हर्तभर्ताधा प्रभुः सरितः विद्युदिन्द्रधनुंषि च प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना ईश्वरात् परतो विद्या विद्याय परतः शिव शिवतर्पतो देवत्वमेव परमेश्वर सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुख सहस्रांशुसहस्रस्य सहस्रचरणेक्षणा भूतादिभूर्भुवस्वश्च महसज्यं तपोजनः प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकम् दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्भुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितम् सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुचिन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं वेदा परं लोकात् परं दिवः परमात्मेत्यभिज्ञातं यद्रूपं तस्य ते नमः अविज्ञेयमनालक्ष्य मद्यानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजरार्धनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वदनप्रदाय नमो नमः सर्वमतिप्रदाय आदिदेवोऽसि देवानाम् ऐश्वर्याय त्वमीश्वरः आदिकर्तासि भूतानाम् देवदेवो दिवाकरः जीवनः सर्वभूतानां देवगन्धर्वरक्षसां मुनि किन्नरसिद्धानां तदैवो रगपक्षिणा स्वब्रह्मत्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान् त्वं कालसृष्टिकर्ता च हर्त धा प्रभुः सरितः विद्युदिन्द्रधनुषि च प्रलयप्रभवश्चैव वक्त्या वक्तः सनातना ईश्वरात् परतो विद्या विद्याय परतः शिव शिवतर्पतो देवत्वमेव परमेश्वर सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुख सहस्रांशुसहस्रस्य सहस्रचरणेक्षणा भूतादिभूर्भुवस्वश्च महसज्यं तपोजनः प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकम् दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्भुष्टं भृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः वेद्यं वेदविदां नित्यम् सर्वज्ञानसमन्वितं सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुचिन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं वेदा परं लोका परं दिवः परमात्मेत्यभिख्यातं यद्रूपं तस्य ते नमः अविज्ञेयमनालक्ष्य मद्यानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजरार्धनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वदनप्रदाय नमो नमः सर्वमतिप्रदाय आदिदेवोऽसि देवानाम् ऐश्वर्याय त्वमीश्वरः आदिकर्तासि भूतानाम् देवदेवो दिवाकरः जीवनः सर्वभूतानां देवगन्धर्वरक्षसा मुनि तदैवो रगपक्षिणा त्वब्रह्मत्वं ब्रह्मदेवत्वं विष्णुत्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान् त्वं कालसृष्टिकर्ता च हर्तभर्ता धा प्रभुः सरितः च प्रलयप्रभवश्चैव भक्त्या वक्तः सनातना ईश्वरात् परतो विद्या विद्याय परतः शिव शिवतर्पतो देवत्वमेव परमेश्वर सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुख सहस्रां सुसहस्रस्य सहस्रचरणेक्षण भूतादिभूर्भुवस्वश्च महसज्यं तपोजनः प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकं दुर्निरीक्षं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्भुष्टम् पृग्वित्रिपुलहादिभिः स्तुतं परमव्यक्तं यद्रूपं तस्य ते नमः वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितम् सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमुचिन्त्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं वेदात् परं लोकात् परं दिवः परमात्मेत्यभिज्ञातं यद्रूपं तस्य ते नमः अविज्ञेयमनालक्ष्य मद्यानगतमव्ययम् अनाधिनिधनं चैव यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्ते दितिजराधनाय नमो नमो रोगविमोचनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वदनप्रदाय नमो नमः सर्वमतिप्रदाय इति श्री ब्रह्मपुराणे ब्रह्मकृतसूर्यस्तुति सम्पू